श्री राम जय राम जय जय राम। अथ श्री राम रक्षा स्तोत्रम विनियोगः। अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बोधकौशिक ऋषिः श्री सीता रामचंद्रो देवता अनुष्टुप् छन्दः सीता शक्तिः श्रीमान हनुमान कीलकम् श्री रामचंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोगः। ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुसम्बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्प्रदीनेत्रं प्रसन्नं वामाङ्कारुडसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रं स्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं साशीतूणधनुर्बाण पाणिं नक्तचरन्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुम्। राम रक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रवत्सलः। दिव्यां विद्यानिधिः पातु कण्ठं भरतवन्दितः सकन्धौ दिव्यायुधः पातु भुजौ भग्नैष्कार्मुकः। करहु सीतापतिः पातु हृद्यं जामदग्निजित् मध्यं पातु खरध्वंसी नाभिं जामवदाश्रियः। सुग्रीवेशः कटी पातु सक्थिनी हनुमत्प्रभु ऊरुरघुत्तमः पातु रक्षः कुलविनाश्कृत। जानुनी सेतु कृत् पातु जङ्घे दशमुखान्तकः पादौ विभीक्षण श्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारये तस्य करस्ताः सर्वसिद्ध्यः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्यहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टावान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखित्वा नः प्रातः प्रबुद्धो बुद्धकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमान् सनः प्रभु। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चेतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षः कुलनिहन्तारौ त्रायतां नो रघुत्तमौ। आतशज्जधनुषा विशुस्पृशावक्षया सुमुखनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नदः कवचे खङ्गी चापबाणधरो युवा गच्छन्मनोर्थान्नश्च रामः पातु सलक्ष्मणः। रामो दासरथिः शूरो लक्ष्मणानुचरो बलिः काकुत्सः पुरुषः पूर्णः कौसल्ययो रघुत्तमः। वैद्यान्तवैद्ययज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् परमेयः प्राक्रमः। इत्येतानि जपन् नित्यं मद्भगवतः श्रद्धान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः।
रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम्भिर्दिव्येन ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकोत्स्थं करुणार्णवं गुणनिधिं विप्रवीर्यं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतन्यं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भृताग्रजः राम राम श्रीराम राम रणकरकश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरुतो मारुतिर्यस्य तं वन्दे रघुनन्दन। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगां जितेन्द्रियं बुद्धिमतां वरिष्ठां वातात्मजं वानरयोध्यमुख्यां श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यं दूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। समान्नास्ति परायणं भरतरं रामस्य दासोऽस्म्यहं रामे चित्ल्यः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्री पुद्कोशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।